अथर्ग्वेदे सप्तमाष्टके प्रथमोऽध्यायः को प्रणिन्दो महेतन कूर्मिन्न विभ्रदर्शसे अभिदेवाम् प्रजास्याः पते जुष्टोऽधिजाहितः सोमोहो हिन्वे विभ्रस्य नारजा कविः अयम् देवे सोमो याति विदर्षणिः स नः पवस्पवाजुश्चक्राणश्चारुमद्धरम् परहिष्मावि वासते स नो भगा आयवाय मे विप्रवीरः सदा वृथः सोमो देवेष्वायवत् स नो पादन् शिश्रवो बृहद् स अवस्वला आयकन्द्रक्षा देवमेतये इन्द्रमिन्द्राय पीतये स नो अर्षाभिदोत्या अन्तमिन्द्राय तोषसे देवान् सखिभ्य आवरम् उत तावणम् भयङ्गोभिरञ्जोहरा आयकम् विनो आ दुरो अवृधे भत्योः पवित्रवक्रमे त्वारेतुरन्दया वने हिन्दुर्देवेषु पद्यते समे सखायो अस्वरन्वने क्रीडन् अपत्यपिम् हिन्दुम् नावा अनोषद तया भव स्वधारयायया पीतो विचक्षसे इन्दोः स्तोत्रे सुवीर्यम् असर्ग्रन्दे भवे एतयेत्याः इव ृथाः परिष्कृता सरिन्दवोषे एव सो एते सोमाः सरिन्दवः प्रयःस्वन्तश्चमोसुताः निन्द्रम् वर्धन्ति कर्मभिः आधा आवता सुहस्य शुक्रागृह्णीतमन्थिनाः गोभिः श्रेणीतमत्सरम् सर्वमस्वधनञ्जय प्रयन्ताराधसोमः अस्मभ्यम् सोमगातुम् व्रजन्ति मर्ध्यम् भव आनन्दशक्षिपाः इन्द्रायत्सरम् मदम् अया सोमस्वकृत्ययाः महश्चिभ्यवर्धत मन्दानमुत्कृषायते कृतानेदस्य कर्त्रा चेदम् वेदस्युकर्हणा कृणा चोम इन्द्रियोरसोमज्रः सहस्रसाभुवत् मुग्ध्यदस्य जायते स्वयङ्कविर्विधर्तरिविप्राजरत्नमिच्छते यदेज्यते रजीणाम् वाजे सर्वदा भरे एषु जिज्ञुषा आमसे तन्ताभ्रलम् समस्थे महो दिवः चारु सुरत्यजे ए महे संवृत्तधृष्टमुख्यम् महामहिमृतं अधस्तार इमकिराजादं सुक्रतो दिवह सुपर्णो अव्यस्यर्परद विष्पस्माहिट्स्वर्द्रशे साथा आरणं रजस्तुरं वोपाव्रतस्य विप्परद अध्ना इन्वाला इन्धियं जायो महित्वमा आनसे पवस्व वृष्टिमासु नोपा मोर्मिन्निमस्परे अयक्ष्मार्हते अयाः पवस्वधारया या कावमन् जन्याः स उपनो गृहम् कृतम् पवस्वधारया यज्ञेषु ते भवेतमः हस्तभ्यम् स न मूर्ते अव्ययम् भवित्रावधारया देवासशृणवन्धिकम् पवमानो अशिष्यद्रक्षांस्य वरङ्गनत् वृत्तवद्रोचयन्धुजाः वृत्ते सुष्मा समे रते सिन्धो रोर्मेस्वनः बाणस्य चोदया पविम् वसवे तहु देहे रते तिस्रो वाचोः मखस्युपाः यदौयदेशिशानवे अव्यो वा रेफलिप्रियं हरिम् हिन्वन्त्यः पवमानम् मधुश्च्युतम्

ो अन्धसो देवामधोर्यते पवमानस्य मरुताः ओमर्धयन् सुतो मदाय पूर्णये कृषन् सोतारमोदये अभ्यर्षविलक्षणपवित्रम् धारया सुतः अभिवादमुदश्रवाः परिद्युक्षः सनत्रतीर्थरद्वाजन् दो अन्धसा लो अर्ष पवित्रः तव प्रत्येभिरत्वभिरव्यो भारे परिप्रियः सहस्रधारो यात्तनाः चरुर्नयस्तमीङ्खयेङ्खय वधैर्वदस्नमीङ्खयुष्पमिन्दवेषाम् पुरुहोतजनानाम् चादिदेशते शतन्न इन्दूतिभिः सहस्रम् वासुदेना पवः स्वमम् भयत्रयिः उत्ते सुष्मासो अस्थो रक्षो भिन्दन्तो अद्रिवः मृतस्वयाः परिस्पृधाः प्रयानि जग्भिजसारथसङ्गे धने स्तवाभिभ्युषा कृता अस्य पवमानस्य दूष्याः ऋजयस्ताम्भिन्वन्दिभ्युतम् हरिन्दतेषु वाजिनम् य मत्सरम् अस्य प्रत्नामनुद्युतम् शुक्रम् दु दुःख्रे अह्रयः पयः सह स्वसामृषिम् अयम् सूर्य इवोपृयम् सरांसि धाव सप्त प्रवतलादिवम् अयम् विश्वाः नितिष्ठति पुरानो भुवनोपरे सोमोहो देवो न सूर्याः मरिणो देवमीहीतये पाजाहङ्कर्ष शिवोपतः पुनानहि

अविसोमऋतम् रहदासुः पवित्रे अर्षति विण्ठम् रक्षा हंसि देभजोः यत्सो मोभाजमर्षति शतम् धाराः अपश्युभाः इन्द्रस्य सक्षमाविशन्न अभित्वायोषणो दशचारन्न कन्यादूषत नृत्यसे सोमसातये आय ममिन्द्राजविष्णवे स्वाधुरिन्दोपरिस्रवतॄन्पाह्यम् वसः ाः सष्टो दिवो नयन्ति वृष्टयाः अर्चावाजम् सहस्रिणम् अभिप्रियाणि काव्या विश्वादक्षाणो अर्षति हरिस्तुञ्जानः आयुधा समरजानः आयुभिरिपो राजे वसौरः श्येनो नवम् सुशीलवे स नो विश्वाः दिवो बसूतो पृथिव्या अरे पुनानहिन्दवाभर रत्समन्दिवति धारा सुतस्यान्धसः रत्सन्देधास्य देव्यवसः रत्स मन्दिवसोः पुरुषं चोरा सहस्राणि दत्महे रत्स मन्दिधा आवदे आययोः त्रिंशदन्तनाः सहस्राणि च दत्महे रत्समन्दिवते पवःस्वगोजिदस्मजिद्विश्वजित्सो होभरण्यजित् प्रजाभद्रत्नमाभर पवस्वाभ्यो अदाभ्यः पवस्पोषदेभ्यः पवस्वधिषणाभ्यः तंसोऽपवमानो विश्वानि दुरितातर अविषेदर्हिषे पवमानः सर्वविदो जायमानो भवो जा महान् इन्दो विश्वाहादसे यत्रेण गायतपवमानम् वितर्षणि सहस्रफर्णसम् अधिवारमपाविशुः अधिवारान् पवमानो अशिष्य तत्करम् अभिधाः वे इन्द्रस्य हाद्याः विशन्न इन्द्रस्य स्वम्भवस्व वितर्षणे

एते पवित्रमूर्भयोः भिक्षरन्ति धारय तेभिर्नः सोमवृणय स नः पुनान आभरयम् भीरवदेशम् ईशा नः सोमविश्वदाः एतमुत्यन्तशक्षिपो भ्रजन्तिमातरम् समिन्द्रे समिन्द्रेणोतमाजुना सुतयेति पवित्रः संसूर्यस्य रश्मिभिः स लोककाय वायवे पोष्णे भव स्पमधुमान् वरुणे च उच्चाते जातमन्धसो दिविशद्धो न्यातते उक्रम् सर्वमहिश्रवाः येनाविश्वा अन्यर्य आद्युम्नानि मानुषाणाम् शिशा आसन्तोपनामहे स न इन्द्राः यज्य वरुणाय मरुत्याः हरि वो वित्परिस्रव पुषु जातमभ्युरङ्गोभिर्भङ्गम् परिष्कृतम् इन्दुम् देवा अजाशिषो अनिर्वर्थम् तु लो गिरौ अभत्सम्व जलीन्द्रस्य हृदम् सनेहे वर्षाणस्योपशङ्गवेः सुखस्वपिषेमिषम् वर्धा समुद्रमुख्यम् अवमानो अजे जलद्दिवश्चित्रन्नतन्यम्

कोषा उ अश्वसा असे सम्मिष्टो अरुषो भवसोपस्थाभिर्न सेतुभिः शीतञ्च्येनो नो निय आधेन्द्रम् वृत्राजहन्तवेमांसम् महीरपः सुवीरा आसोपयन्धराजये सोममेभ्यः पुराणो वर्धनो गिराः वन्वन्त आमुराः ोमौ व्रतेषु जागृहि अपर्धन् पवते मृथोऽपसो मोहरा अरुणः गच्छन्दिन्द्रस्य निष्कृतम् अहो नो राजः परपवमानजने मृथाः रान्दो वीरपत्यशाः नत्वा आशतञ्जलः कृतो राजो दित्सन्तनन्न यद्भुना मखस्य से पवस्तेन्दो वृषाः सुतः कृतेनो यशसो जनेः विश्वा अपद्विषो जहि अस्य ते सख्ये भजम् यवे एन्दोत्युम् न उत्तमे सा सत्यामपृतन्यतः या ते एभिन्यायुधा दिग्नि सन्ति दूर्पणे रक्षाः समस्य नो एते असग्रमिन्दवस्थिरः पवित्रमाशवाः विश्वा विघ्नन्तो दुरिता पुरुषुगातो कायवाजिनाः तनाः कृण्वन्तो हर्वते कृण्वन्तो हरिभोगवेः घर्षन्ति सुस्तुतिम् इडाः संयतम् असाभ्यम् शुर्मदाः जाप्सु लक्षो गिरिष्ठाः श्येनो नयो निवासरत् शुभ्रबन्धो नृभिः सुतः सदन्तिः आदेमस्पन्न हेतारोषो ओशुभन्नवृताय मध्यो रसंः या स्नेतालाः मधुश्चुतो सुग्रमिन्द ऊतयेभिः पवित्रमासदः सो अर्षेन्द्राय पीतयेः त्रिलो रोमाण्यं व्ययाः सीदन्यो नावनेष्व त्वमिन्दो परिस्रभस्वादिष्ठो अङ्गिरोऽप्यः परिवोभिः खृतम् वयाः अयम् वितर्ष निर्हितः पवमानः सेतति एष विषा पृषौ रतः पवमानोऽशस्तिहा करत्वसोदिताशुषेः आपवस्व रलिङ्गो मन्दमश्विनम् पुरुश्चन्द्रम् पुरुःस्पृहम् देशस्य परिषिद्यते मनुमृज्यमाहन आजुभिः उरुगायः कविक्रतुः सहस्रो दिशतानो रजसः कविः इन्द्राय भव देवदाः किरा जात इह सु इन्दुरिन्द्राय धीयते गिर्यो नाहावसतापि वा भवमानः सुतो नृभिः सोमोभाजमिवासरत् चमोषक्मनासदम् तन्त्रि पृष्ठे त्रिबन्धुरे रथे युञ्जन्ति जातवे ऋषेणाम् सप्तदेतिभिः तं सो अवतारो धनस्कृतमाशुम् राजातवे जा हरिम् विनोदवाजिनम् आविषम् कलशम् सुतो विश्वा हर्षन्नभिश्रियाः शूरो न गोषु तिष्ठति आत इन्दो मदायगम्भयोः जायवाः देवा देवेभ्यो भवतो रः सोमम् पवित्रः सृजता मधुमत्तमम् देवेभ्यो अदेवश्रुत्तमम् एते सोमा असृक्षतगृणाना श्रवसे महे मदिन्दमस्य धारया अभिगव्या आनि वीतयेः नम्ना पुनो अर्षसे सनत्वा आदः परिश्रव नो गोमधीरिषो विश्वाः अर्षपरिष्टुभाः जमदग्निना नवस्वपाचो अग्रियसोपचित्राभिरोधिभिः अभिविश्वाः निकाव्याः त्वम् समुद्र्याः अपोग्रियोमेजय तुभ्ये मा भुवनागवेमहिम्नेशो मतस्थिरे तुभ्यमर्षन्ति सिन्धवः प्रदेहे निवो नभृष्टयोशश्च तार अभिशुक्रामुपस्थिरम् इन्द्रायेन्दुम्

इन्द्राय विष्णवे सोमः कलशे अक्षरत् मधुमाम् अस्तु वायवे एते असृग्रमाशवो दिह्रा हंसि वभ्रवाः सोमाहारदस्य धारया इन्द्रम् वर्धन्तो अब्दुरः कृन्तो विश्वमार्यम् अपघ्नन्तो अरामः अनुस्वमारजोऽभ्यर्षन्ति अरा अरा बभ्रवाः इन्द्रम् गच्छन्त इन्दवः अयापवस्वधाराय सूर्यमरोऽयः मारुशीरपः अयुक्तसूरभेतसम्भवमानो मनावधि अन्तरिक्षेण जातवे उतत्या हरितो दशशूरो अयुक्तजातवे इन्दुरिन्द्र इति क्रुवन् अरेतो वायवे सुर इन्द्रात्सरम् सुञ्चत रयिमस्पभ्यम् सोमदुष्टरम् यो दूणाशोऽपनुष्यता अभ्यर्षसहस्रिणम् रयिम् गोमन्दमष्पिनम् अभिवादमुदश्रवाः सोमो देवो न सूर्यो त्रिभिः पवते सुतः तथा नः कलशेरसम् एते धामान्यार्याः शुक्रारतस्य धारया जङ्गोमन्दमक्षरन् सुता इन्द्रायमज्रिणे सोमाः सो दध्या शिरः पवित्रमत्यक्षरन् प्रसो ओम मधुमत्तमो राजे अर्ष पवित्रः मधो यो देहे पवीतमः तमेः हृदन्नायमोहरिन्न तेषु वाजिनम् इन्दुमिन्द्राय मत्सरम् आपवस्पहिरण्यवदश्वा

युमारोहधर्मणा समुद्रमाविषाम् पवसेत्सोत्सरः पुनः स्वादे एव जुञ्जनम् पवमानाः स्रक्षतसोमाः शुक्रा स हिन्दवः अभिविश्वाः निकाव्याः पवमाना स आशवः शुक्राः सृक्रमिन्दवः क्षन्तो विश्वाः वद्विषाः अवमानादिवस्पर्यन्तरिक्षादश्रक्षत पृथिव्याः तिशाने पुराणः सोऽमधारयेन्दो विश्वाः पश्रिताः यदि रक्षा सुक्रतोभ्यं सोऽक्षसोऽभ्यनिक्रदमन्तम् शुष्णमुत्तमम् अस्मैवसो ओनिधारय सोऽया निपार्थिवा इन्दो विश्वाः निवार्याः कृषा आसो मध्यमाम् असि वृषा आदेवस्ते ल्यम् शवो वृषावनम् वृषामदाः सत्यम् वृषं लृषेदसे अश्वो न चक्रतो वृषासङ्गा इन्दोऽसमर्वतः विनो ओराजे दुरोऽवृधे असृक्षतप्रवाजिनो अगम्यासो मासो अश्वया शुप्रासो अवीरजा शवाः

नो वादमिष्यसि पवमानविधर्मणि अग्रान् देवो न सूर्याः इन्दुः पविष्टदे तनः प्रियः कवीनाम् मते सृजदश्वम् रसेरिवा ऊर्मिर्यस्तेः पवित्रहा देहे वावेः पर्यक्षरत् सीतम् रतस्य योतिमा स नोः अर्ष पवित्रहामतो यो देहे पवीतमः इन्दविन्द्राय पीतदेः ृत्यमा नो मेशिवेः इन्दोः रुजाभिगायिः पुराणोस्फत्योर्जनाय गिर्वशिरम् पुराणो देवमेतजमिन्द्रस्य जाहि युदानो पुराणो वाजगिरयतः प्रिन्दवोच्छाः समुद्रमाशवाः त्रियाद्य परमृजानास आयवो वृथामिन्दवः अग्मन्नृतस्य योनिमा परिणो याह्यस्तयो विश्वाप सोम्योजसा आहितः शर्म वीरभद मिमाहादिमन्रेतसः पदयुजानऋक्वभिः प्रयत्समुद्र आहितः आयत्योनिम् हिरण्यजमाशुरतस्य वीरदे जहाद्य प्रजेतसः अभिवेना अनूषते यच्छन्ति प्रचेतसः मज्जन्त्यभिजेतसः इन्द्रायेन्दो गरुत्वे पवस्वमधुमत्तमः हृदस्य योनिमासदम् तन्त्वाभिप्राहावचोभितः परिष्कृन्ति मेधसाः सन्तामृजन्त्ययवाः प्रसन्ते मित्रोऽर्यवापिबन्ति वरुणः कवे अपमानस्य मरुताः ितम् पुराणो वाचमिष्यसे इन्दोसहस्रफर्णसम् पुतो सहस्रफर्णसम् वाचम् सोममखस्य भर पुराण इन्दवेषाम् पुरुहोतजनानाम् प्रियः समुद्रमाविश न विद्युदत्या हृतापरिष्टो भवन्त्या कृपा सोमाः शुक्रागवा शिरः हेतृभिर्यत आवाचम् ज्यक्रमेत श्रीदन्तो मनुषो यथा ऋथक्सो अस्वस्तये सञ्जग्मानो दिवः कविः अवस्थसूर्यो दृशे इति सप्तमाष्टके प्रथमोऽध्यायः